अथ 54 सर्गः। स्वबलस्य च घातेन अङ्गदस्य बलेन च राक्षसः क्रोधमाविष्टो वज्रदंष्ट्रो महाबलः विस्फार्य च धनुर्घोरम् शक्राशनिसमप्रभम् बाणराणामनीकानि प्राकिरच्छरवृष्टिभिः राक्षसाश्चापि मुख्यास्ते रथेषु समवस्थिताः नानाप्रहरणाः शूराः प्रायुध्यन्त तदारणे वानराणाम् च शूरास्तु ते सर्वे प्लवगर्षभाः अयुध्यन्त शिलाहस्ताः समवेताः समन्ततः तत्रायुधसहस्राणि तस्मिन्नायोधने भृशम् राक्षसाः कपिमुख्येषु पातयाञ्चक्रिरे तदा वानराश्चैव रक्षस्सु गिरिवृक्षान् महाशिलाः प्रवीराः पातयामासुर्मत्तवारणसन्निभाः शूराणाम् युध्यमानानाम् समरेष्वनिवर्तिनाम् तद्राक्षसगणानाम् च सुयुद्धम् समवर्तत प्रभिन्नशिरसः केचिच्छिन्नैः पादैश्च बाहुभिः शस्त्रैरर्दितदेहास्तु रुधिरेण समुक्षिताः हरयो राक्षसाश्चैव शेरतेगाम् समाश्रिताः कङ्कगृध्रबलाढ्याश्च गोमायुकुलसङ्कुलाः कबन्धानि समुत्पेतुर्भीरूणाम् भीषणानि वै भुजपाणिशिरश्छिन्नाश्छिन्नकायाश्च भूतले वानरा राक्षसाश्चापि निपेतुस्तत्र भूतले ततो वानरसैन्येन हन्यमानम् निशाचरम् प्राभज्यतबलम् सर्वम् वज्रदंष्ट्रस्य पश्यतः राक्षसान् भयवित्रस्तान् हन्यमानान् प्लवङ्गमैः दृष्ट्वा सरोषताम् राक्षो वज्रदंष्ट्रः प्रतापवान् प्रविवेश धनुष्पाणिस्त्रासयन् हरिवाहिनीम् शरैर्विदारयामास कङ्कपत्रैरजिह्मगैः बिभेदवानरांस्तत्र सप्ताष्टौ नवपञ्च च विव्याधपरमक्रुद्धो वज्रदंष्ट्रः प्रतापवान् त्रस्ताः सर्वे हरिगणाः शरैः सङ्कृप्तदेहिनः अङ्गदम् सम्प्रधावन्ति प्रजापतिमिव प्रजाः ततो हरिगणान् भग्नान् दृष्ट्वा वालिसुतस्तदा क्रोधेन वज्रदंष्ट्रम् तमुदीक्षन्तमुदैक्षत वज्रदंष्ट्रोऽङ्गदश्चोभौ यो युध्येते परस्परम् चेरतुः परमक्रुद्धो हरिमत्तगजाविव ततः शतसहस्रेण हरिपुत्रम् महाबलम् जघानमर्मदेशेषु शरैरग्निशिखोपमैः रुधिरोक्षत सर्वाङ्गो वालिसूनुर्महाबलः चिक्षेप वज्रदंष्ट्राय वृक्षम् भीमपराक्रमः दृष्ट्वा पतन्तम् तम् वृक्षमसम्भ्रान्तश्च राक्षसः चिच्छेदबहुधासोऽपि मथितः प्राप तद्भुवि तम् दृष्ट्वा वज्रदंष्ट्रस्य विक्रमम् प्लवगर्षभः प्रगृह्य विपुलम् शैलम् चिक्षेप च ननाद च तमापतन्तम् दृष्ट्वा स रथादाप्लुत्य वीर्यवान् गदापाणिरसम्भ्रान्तः पृथिव्याम् समतिष्ठत अङ्गदेन शिलाक्षिप्ता गत्वा तुरणमूर्धनि स चक्रकूबरम् साश्वम् प्रममाथ रथम् तदा ततोऽन्यच्छिखरम् गृह्य विपुलम् द्रुमभूषितम् वज्रदंष्ट्रस्य शिरसि पातयामास वानरः अभवच्छोडितोद्गारी वज्रदंष्ट्रः सुमूर्च्छितः मुहूर्तमभवन्मूढो गदामालिङ्ग्य निःश्वसन् सलब्धसंज्ञो गदया वालिपुत्रमवस्थितम् जघानपरमक्रुद्धो वक्षो देशे निशाचरः गदाम् त्यक्त्वा ततस्तत्र मुष्टियुद्धमकुर्वत अन्योन्यम् जघ्नतुस्तत्र तावुभो हरिराक्षसौ रुधिरोद्गारिणौ तौ तु प्रहारैर्जनितः श्रमौ बभूवतुः स्वविक्रान्तावङ्गारकबुधाविव ततः परमतेजस्वी अङ्गदः प्लवगर्षभः उत्पाट्य वृक्षम् स्थितवानासीत् पुष्पफलैर्युतः जग्राह चार्षभम् चर्म खड्गम् च विपुलम् शुभम् किङ्किणीजालसञ्छन्नम् चर्मणा च परिष्कृतम् चित्रांश्च रुचिरान् मार्गांश्चेरतुः कपिराक्षसौ
जघ्रतुश्च तदान्योन्यम् मर्दन्तौ जयकाङ्क्षिणौ व्रणैः सास्त्रैरशोभेताम् पुष्पिताविव किंशुकौ युध्यमानौ परिश्रान्तौ जानुभ्यामवनीम् गतौ निमेषान्तरमात्रेण अङ्गदः कपिकुञ्जरः उदतिष्ठत दीप्ताक्षो दण्डाहत इवोरगः निर्मलेन सुधौतेन खड्गेनास्य महच्छिरः जघानवज्रदंष्ट्रस्य वालिसूनुर्महाबलः रुधिरोक्षितगात्रस्य बभूव पतितम् द्विधा तच्च तस्य परीताक्षम् शुभम् खड्गहतम् शिरः वज्रदंष्ट्रम् हतम् दृष्ट्वा राक्षसा भयमोहिताः त्रस्ता ह्यभ्यद्रवन् लङ्काम् बध्यमानाः प्लवङ्गमैः विषण्णवदनादीनाः क्रिया किञ्चिदवाङ्मुखाः निहत्यतम् वज्रधरः प्रतापवान् स वालिसूनुः कपि सैन्यमध्ये जगामहर्षम् महितो महाबलः सहस्रनेत्रस्त्रिदशैरिवावृतः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 45 सर्गः।